श्री त्रिपुरभैरवी हृदयं मेरौ गिरिवरे गौरी शिवध्यानपरायणा पार्वती परिपप्रच्छ परानुग्रहवाञ्छया श्रीपार्वती उवाच भगवन् त्वन्मुखाम्बोजाच्युता धर्मा अनेकशः पुनः श्रोतुं समिच्छामि भैरवी स्तोत्रमुत्तमं श्रीशङ्कर उवाच शृणुदेवि प्रवक्ष्यामि भैरवी हृदयाह्ययं स्तोत्रं तु परमं पुण्यं सर्वकल्याणकारकं यस्य श्रवणमात्रेण सर्वाभीष्टं भवेत् ध्रुवं विन्याद्यानादिना वापि भैरवी परितुष्यति ॐ अस्य श्रीभैरवी हृदयमन्त्रस्य दक्षिणामूर्तिः ऋषिः प्लङ्गिश्छन्दः भयविध्वंसिनी भैरवी देवता हकारो बीजं ह्रीं शक्तिः रैः कीलकं सर्वभयविध्वंसनार्थे जपे विनियोगः अथ करन्यासः ॐ ह्रीं अङ्गुष्ठाभ्यां नमः ॐ श्रीं तर्जनीभ्यां नमः ॐ ऐं मध्यमाभ्यां नमः ॐ ह्रीं कणामिकाभ्यां नमः ॐ श्रीं कनिष्ठिकाभ्यां नमः ॐ ऐं करतलकरपृष्ठाभ्यां नमः अथाङ्गन्यासः ॐ ह्रीं हृदयाय नमः ॐ श्रीं शिरसे स्वाहा ॐ ऐं शिखायै वषट् ॐ ह्रीं कवचाय हुं ॐ श्रीं नेत्रत्रयाय वषट् ॐ ऐं अस्राय फट् ध्यानं देवैर्देयां त्रिनेत्रामसुरभट गणारण्यघोराग्रिरूपां रौद्रीं रक्ताम्बराढ्यां रतिघटघटितो रोजयुग्मोग्ररूपां चन्दार्द्रभ्राजि भव्याभरण करदल सद्वालबिम्बां भवानी सिन्दूरापूरिताङ्गी त्रिभुवनजननीं भैरवीं भावयामि पञ्चचामरवृत्तं भवभ्रमत्समस्तभूतवेदमार्गदायिनीं दुरन्तदुःखदारिणीं सुरद्रुहां भवप्रदां भवान्धकारभेदनप्रभाकरां मितप्रभां भवच्छिदां भजामि भैरवीं सदा उरः प्रलम्बितामिह माल्यचन्द्रबालभूषणां नवाम्बुदप्रभां सरोजचारुलोचनत्रयां सुपर्व बृन्दवन्दितां सुरापदन्तकारकां भवानुभावभाविनीं भजामि भैरवीं सदा अखण्डभूमिमण्डलैकभारधीरधारिणीं सुभक्तिभावितात्मनां विभूतिभव्यदायिनीं भवप्रपञ्चकारिणीं विहारिणीं भवाम्बुधौ भवस्य हृदयभाविनीं भजामि भैरवीं सदा शरच्चमत्कृतार्थचन्द्रचन्द्रिका विरोधिक प्रभावती मुखाब्ज मञ्जुमाधुरी मिलद्गिरां भुजङ्गमालया नृमण्डमालया च मण्डितां सुभक्तिमुक्तिभूतिदां भजामि भैरवीं सदा सुधां सुसूर्यवह्निलोचनत्रयान्विताननां नरान्तकान्तकप्रभूति सर्वदत्तदक्षिणां सुमण्डचण्डकण्डनप्रचण्डचन्द्रहासिनीं तमोमतिप्रकाशिनीं भजामि भैरवीं सदा त्रिशूलिनीं त्रिपुण्ड्रिणीं त्रिखण्डिनीं त्रिदण्डिनीं गुणत्रयातिरिक्तमप्यचिन्त्य चित्स्वरूपिणीं सवासवादितेयवैरिवृन्दवशं भेदिनीं भवप्रभावभाविनीं भजामि भैरवीं सदा सुदीप्तकोटिबालभानुमण्डलप्रभाङ्गभां दिगन्तधारितान्धकारभूरिपुञ्जपद्वती विजन्मनित्यधर्मनीतिवृद्धिलग्रमानसां सरोजरोचराननां भजामि भैरवीं सदा चलत्सुवर्णकुण्डलप्रबोलसत्कपोलरुक् समाकुलाननाम्बुजस्त शुभ्रकीरनासिकां सचन्द्रबालभैरवास्य दर्शन स्पृहच्चकोर नीलकञ्चदर्शनां भजामि भैरवीं सदा इदं ह्यदाख्यसङ्गतस्त्वं पठन्ति ये निशं पठन्ति ते कदापि नान्दकूपरूपवद्भवे भवन्ति च प्रभूतभक्तिमुक्तिरूप उज्ज्वलाः स्तुता प्रसीदति प्रमोदमानसा च भैरवी यशो जगत्यजस्रमुज्ज्वलञ्जयत्यलंसमो न तस्य जायते पराजयोऽञ्जसा जगत्त्रये सदा स्तुतिं शुभामिमां पठत्यनन्यमानसो भवन्ति तस्य सम्पदोऽपि सन्ततं सुखप्रदाः जप पूजादिकात् सर्वाः स्तोत्रपाठादिकाश्च याः भैरवी हृदयस्यास्य कलान्नार्हन्ति षोडशीं किमत्र बहिनोत्रेण शृणुदेवि महेश्वरी नातः परतरं किञ्चित् पुण्यमस्ति जगत्त्रये इति श्रीभैरवकुलसर्वस्ये श्रीभैरवी हृदयस्तोत्रम्।